कल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तुभारे सर्वाणि रूपाणि विचित्य धीराः शतशरः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्याहम् एवनाहं महिमानस्तचन्दे यत्र पूर्वे आध्यात्मन्ति देवाः अभ्यसम्भूत प्रतिविरसात् विश्वकर्मणः समवर्तकालीन् तद्यस्तथा विदधत्रूपमेधि तत्पुरुषस्य विश्वमाजानमग्रेः वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तुभारे सर्वाणि रूपाणि विचित्य धीराः नमामि कृत्वा अभिवदन्त्यया दाता पुरस्तात् यमुनाजहान् तत्रविद्वान् प्रतिशतसहस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यजन्त देवाः तानि धर्माणि प्रथमान्याहम् तेहनाहं महिमानस्तचन्दे यत्र पूर्वे आध्यात्मन्ति देवाः अभ्यसम्भूत प्रतिविरसात् विश्वकर्मणः समवर्तकालीन् तद्यस्तथा विदधत्रूपमेधि तत्पुरुषस्य विश्वमाजानमग्रेः वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यमयजन्त देवाः
चन्द्रे यत्र पूर्वे आद्याद्सन्ति देवाः तत्यर्थं भूतप्रकृतिरसाहास्य विश्वकर्मणस्तमवर्तकालीं तस्य विदधद्रूपमेधि तत्पुरुषस्य विश्वकृत्समाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आविद्यवर्णं तमसः परस्तात् स एवं विद्वानमृत इह भवति नान्यः सन्ता विद्यते यनाय प्रजापतिश्चरति सर्वे हंसः अजायमानो बहुधा विजायते तस्य तेषा परीयान्ति मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो आतपति यो देवानां प्रोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः ते अग्रे तदब्रुवन् मधुवादारुदायते मधुक्षरं विसिन्धवः मदीनशं क्रोशसि मदनक्तमुतोषसि मधुमत्पार्थिवं व्रजः मधुज्यौरस्तु नः पिता मधुमान्नो अस्तु सूर्यः मार्गीर्भावो भवन्तु नः ॐ मधु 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 धिको सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं ततं विश्वतः परमं नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वभास्मे परगुं सात्वततं शिवमद्भुतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरं ब्रह्म तत्त्वं नारायणं परः यस्य किञ्चित् जगद्यस्मिन् दृश्यते श्रूयते वा अन्तर्बहिर्षतः व्याप्य नारायणस्थितः अन्धमव्ययं कवितं समुद्रेकं विश्वशम्भोम् आत्मकोशप्रतीकाशकं हृदयं चाप्यधोमुखम् अधो नित्याभिदस्यान्तो आप्यागुपरितिष्ठति संस्थापयति कुण्डेन महापादतलमस्तकम् तस्य मध्ये वह्निशिखा निर्योगाभिवस्थितः नीयतो यतमद्यस्य विद्युल्लेखेव महात्मना
सत्यं परं ब्रह्म पौरुषं कृष्णपुङ्गळम् ऊर्ध्वरेखं विरूपाक्षं विश्वरूपाय वै नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ